तत्पार्श्वस्थां श्रियं देवीं सम्पूज्य श्रीधरप्रियां ततो नामसहस्रेण तोषयेत् परमेश्वरी। नामरत्नावलीस्तोत्रमिदं यः सततं पठेत् प्रसादाभिमुखी लक्ष्मीः सर्वं तस्मै प्रयच्छते। यस्या लक्ष्म्यश्च सम्भूव शक्तयोः विश्वगाः सदा कारणत्वेन तिष्ठन्ति जगत्यस्मिंश्चराचरे। तस्मात् प्रीता जगन्माता श्रीर्यस्याच्युतवल्लभा सुप्रीताः शक्तयस्तस्य सिद्धिमिष्टां दिशन्ति। एक एव जगत्स्वामी शक्तिमानच्युतः प्रभुः तदंश शक्तिमन्तोऽन्ये ब्रह्मेशानादयो यथा तथैवैका पराशक्तिः श्रीस्तस्य करुणाश्रया ज्ञानादिशां गुण्यमयी। या प्रोक्ता प्रकृतिः परा एकैव शक्तिः श्रीस्तस्याः द्वितीयात्मनि वर्तते परा परेषि सर्वेषि सर्वाकारसनातनी। अनन्तनामधेया च शक्तिचक्रस्य नायिका जगच्चराचरमिदं सर्वं व्याप्य व्यवस्थिता। तस्मादेकैव परमा श्रीर्ज्ञेया विश्वरूपिणी सौम्या सौम्येन रूपेण संस्थिता नटजीववत्। यो जगति पुंभावः स विष्णुरिति निश्चयः। या यातु नारीभावस्य तत्र लक्ष्मीर्व्यवस्थिता। प्रकृतेः पुरुषाश्चान्यस्मृतियो नैव विद्यते अथ किं बहुनोक्तेन नरनारीमयो हरिः। अनेकभेदभिन्नस्तु क्रियते परमेश्वरः महाविभूतिं दयितां ये स्तुवन्त्यच्युतप्रिया। ते प्राप्नुवन्ति परमां लक्ष्मीं संशुद्धचेतसः। पद्मयोनिरिदं प्राप्य पठन् स्तोत्रमिदं क्रमात् दिव्यमष्टगुणैश्वर्यं तत्प्रसादाच्च लब्धवान् सकामानां च फलदामकामानां च मोक्षदां पुस्तकाख्यां भयत्रात्रीं सितवस्त्रां त्रिलोचनां महापद्मनिषण्णां तां लक्ष्मीमजरतां नमः। करयुगलगृहीतं पूर्णकुम्भं दधाना क्वचिदमलगतस्था शङ्खपद्माक्षपाणिः। क्वचिदपि दयिताङ्गे चामरव्यग्रहस्ता क्वचिदपि शृणिपाशं बिभ्रहेमकान्तिः। इत्यादि ब्रह्मपुराणे काश्मीरवर्णने हिरण्यगर्भहृदये सर्वकामप्रदायकं पुरुषोत्तमप्रोक्तं श्रीलक्ष्मीसहस्रनामस्तोत्रं समाप्तं। सन्मङ्गलानि भवन्तु।